सावधानाः भवन्तु। होराद्वयं परस्परवार्ता न शक्यते। श्रोतव्यं, प्रश्नानाम् उत्तराणि च दातव्यानि। आदौ मङ्गलाचरणम्, अतः सरस्वती वंदना वक्तव्या। अहम् एकां पङ्क्तिं वदिष्यामि, अनन्तरं भवन्तः अनुवर्तनं कुर्वन्तु। पूर्णं सामूहिकं गायनं नास्ति। एकां पङ्क्तिम् अहं वदिष्यामि, अनन्तरं भवन्तः वदन्तु। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रा या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शंकर प्रभृतिभिः भिर्न वक्तव्यं, तत्र स्थगनीयमस्ति, अतः भिः इति वक्तव्यम्। या ब्रह्माच्युत शंकर प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती। निःशेषजाड्यापहा शुक्लां ब्रह्म विचारसार परमा आद्यां जगद्व्यापिनी वीणा पुस्तकधारिणी हस्ते स्फाटिकमालिकां विदधती पद्मासने संस्थिता वन्दे तां परमेश्वरीं भगवतीं। बुद्धिप्रदां शारदां अद्यतनं पंचांगं वदिष्यति। अद्यतनं पंचांगं तत्र मुखं करोतु। युगाभ्यः चतुर्विंशतिः अधिक एकशतोत्तर पञ्चसहस्रम् नरनाम संवत्सरः दक्षिणायनम् वर्षा ऋतुः भाद्रपदमासः कृष्णपक्षः एकादशी तिथिः आर्द्रा नक्षत्रं भौमवासरः। अद्यतनं दिनं सर्वेषां कृते शुभं भवेत्। धन्यवादः। श्वः सर्वेषां हस्ते पञ्चाङ्गस्य क्रमः भविष्यति। नहीं, श्वः भविष्यति। गीतं गायामः। हरि ओम। अधुना श्वेतफलके यत् गीतमस्ति तद् वयं गायामः।
पूर्वम् अहं गायामि अनन्तरं श्रुत्वा श्रुत्वा भवन्तः भवत्यः गायन्तु अस्तु मृदपि च चन्दनमस्मिन् देशे मृदपि च चन्दनमस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामा बालाः सर्वे श्रीरामा हरिमन्दिरमिदमखिल शरीरम् धनशक्ति जनसेवायै यत्र च क्रीडायै वनराजः धेनुर्माता परमशिवा धेनुर्माता परमशिवा नित्यं प्रातः शिवगुणगानम् दीपनुतिः खलु शत्रुपरा यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामा बालाः सर्वे श्रीरामा भाग्यविधायिनि जाजितकर्म यत्र ब्रह्मा श्रियमर्जयति त्यागधनानां तपोनिधीनां गाथां गायति कविवाणी गाथां गायति कविवाणी गंगाजलमिव नित्यनिर्मलम् गंगाजलमिव नित्यनिर्मलम् ज्ञानं संसति यतिवाणी यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामा बालाः सर्वे श्रीरामा मृदपि च चन्दनमस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामा बालाः सर्वे श्रीरामा यत्र नैव स्वदेह विमोहः युद्धरतानां वीराणां यत्र कृषकाः कार्यरताः सन् पश्यति जीवन साफल्यम् पश्यति जीवन साफल्यम् जीवन लक्ष्यं नहि धन पदवी यत्र च परशिव पद सेवा यत्र च बाला देवी स्वरूपा बालाः सर्वे श्रीरामा
देशे मृगविरचन्दनमस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् यत्र च देवी स्वरूपा बालाः सर्वे श्रीरामाः बालाः सर्वे श्रीरामाः बालाः सर्वे श्रीरामाः बालाः सर्वे उपवेशनस्य व्यवस्था किञ्चित् परिवर्तनीया अस्ति। याः महिलाः सन्ति ताः सर्वाः अग्रे अस्मिन् भागे आगत्य उपविशन्ति। पुनः रिक्त आसन्दाः मध्ये न संस्थापनीयाः। ये पृष्ठे सन्ति ते अग्रे आगच्छन्तु, उपविशन्तु। सर्वाः महिलाः निवेद्यन्ते अग्रे आगत्य उपविशन्तु। परस्पर वार्ता मास्तु, मौनेन आगत्य उपवेष्टव्यम्। मौनेन आगत्य उपवेष्टव्यम्, कोलाहलः न करणीयः। आदौ अग्रिमआसन्दाः पूरणीयाः, अनन्तरं पृष्ठभागं गन्तव्यम्। परस्पर वार्ता न करणीया। श्वः आरभ्य एषा व्यवस्था भविष्यति। पृष्ठभागे ये सन्ति ते अग्रे अस्मिन् भागे अपि आगन्तुं शक्नुवन्ति। संभाषणस्य यदा आरम्भः भवति तदा आदौ स्वपरिचयः देयः। अतः परिचयात् आरभ्य संभाषणम्। मम नाम श्रीशः। मम नाम मम न उक्तवान्। मम नाम श्रीशः। मम नाम श्रीशः। भवतः नाम किम्? मम नाम संदीप। नामः न नाम। मम नाम संदीप। संदीपः। भवतः नाम किम्? मम नाम नारायणः। भवतः नाम किम्? मम नाम शुभम। शुभम। भवतः नाम किम्? मम नाम कृष्णकान्तः। कृष्णकान्तः। भवतः नाम किम्? मम नाम धर्मेन्द्रः। तं पृच्छतु। पृष्ठभागे यः अस्ति उद्धाय पृच्छतु। भवतः नाम किम्? भवतः नाम किम्? मम नाम अमरः। भवान् पृष्ठभागे यः अस्ति तस्मै पृच्छतु। भवतः नाम किम्? मम नाम शिवम मिश्रः। मम नाम शिवम मिश्रः। भवतः नाम किम्? भवतः नाम पूर्वं वदतु, अनन्तरं तस्मै पृच्छतु। पूर्वं स्वस्य नाम वदतु। उच्चैः उच्चैः सर्वे शृणुयुः। मम नाम अनुभव कुमार पांडे।
सन्दीपः भवत्याः नाम किम् भवत्याः नाम आकांक्षा भवत्याः नाम किम् ट्विंकल भवत्याः नाम किम् गौरी भवत्याः नाम किम् सुनीता इदानीं भवती पृच्छतु स्वयं वदतु मम नाम सुदीप्ता भवत्याः नाम किम् मम नाम सुदीप्ता भवत्याः नाम किम् प्रियंका इति पर्याप्तं भवती पार्श्वे पार्श्वे अस्ति कां पृच्छतु कामपि पृच्छतु प्रथमनाम स्वस्य नाम उच्चैः उच्चैः अनुकरण पार्श्वे पार्श्वे अस्ति महिला इदानीं भवतः नाम किम् आजादः भवत्याः नाम किम् मम नाम नम्रता भवती पृच्छतु नाम किं कस्मै अपि भवतः नाम किम् मम नाम अभिनवः भवत्याः नाम किम् मम नाम नम्रता इदानीं भवान् उत्तिष्ठतु स्वस्य नाम वदतु अनन्तरं पृच्छतु मम नाम अभिषेकः भवत्याः नाम किम् मम नाम रत्ना भवत्याः नाम किम् भवतः भवतः भवत्याः भवतः सर्वे वदतु भवतः भवतः भवत्याः भवान् आगच्छतु अत्र तिष्ठतु भवतः नाम किम् मम नाम अमित कुमारः अस्ति अमित कुमारः सः अमित कुमारः सः कः सः अमित कुमारः सः कः भवती गच्छतु भवती गच्छतु भवत्याः नाम किम् मम नाम सुदीप्ता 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 भवत्याः नाम किम् सुदीप्ता सा सुदीप्ता सः करदीपः
करदीपः सः कः गोलदीपः गोलदीपः सः कः सः गोलदीपः सः तत्र फोल्डर मध्ये चित्राणि सन्ति तत्र दोषः अस्ति वर्तने दोषः घटी दीर्घम् आवश्यकम् अग्रे लेखनी सा का लेखनी पुनः पूर्णी सा का पुनः पूर्णी अंकनी अंकनी सा का कर्तरी निद्रा न करणीया दूरवाणी का दूरवाणी वर्णलेखनी सा का निद्रा करण्याचे जलम मुखे दर्वी सा का दर्वी कू अत्र कू दीर्घ आवश्यकः दोषः कूपी का कूपी योजिनी का योजिनी सम्मार्जनी का सम्मार्जनी सम्मार्जनी का द्रोणी का द्रोणी साद्रोणी का द्रोणी साद्रोणी एकां पंक्तिं त्यजतु कारणं विलम्बेन अपि महिलाः आगच्छन्ति एकां पंक्तिं त्यजतु महिलाः अग्रे भवन्तु एका केवलम् एका पंक्ति
कपाटिका का कपाटिका कुंचिका का कुंचिका अग्निपेटिका का अग्निपेटिका अग्निशलाका का अग्निशलाका मापिका का मापिका दिनदर्शिका का दिनदर्शिका पेटिका का पेटिका यान पेटिका का पेटिका यान पेटिका पेटिका यान पेटिका का सायान पेटिका वार्ता पत्रिका वार्ता का वार्ता पत्रिका गृहम तद्गृहम तत्किम पुष्पम तत्पुष्पम किम पुष्पम छत्रम किम छत्रम विमानम किम विमानम अग्रे लोकयानम किम लोकयानम रेलयानम किम रेलयानम व्यजनम किम व्यजनम फेनकम किम फेनकम दंतफेनकम किम दंतफेनकम संगणकम किम संगणकम दूरदर्शनम दूरदर्शनम किम पुस्तकम किम पुस्तकम औषधम किम औषधम क्षालन यंत्रम किम यंत्रम क्षालन यंत्रम किम क्षालन यंत्रम सीवन यंत्रम किम सीवन यंत्रम क्रीडांगणम अग्रे वदन्तु भवन्तः एव आं प्रश्नान् न पृच्छामि इदानीं भवन्तः स्वयमेव उत्तराणि वदन्तु दूरे अस्ति अतः सर्वदा सहाय वक्तव्यं एषा का एषा भगिनी सम्यक् एषा भगिनी सः महोदयः
सः महोदयः एषा का एषा गौरी सा गौरी भवान् एषः कः एषः शास्त्री महोदय शास्त्री महोदयः किमपि वदतु एषः कः शुभम् एषः कः सः कृष्णकान्तः कृष्णकान्तः कः परस्पर इदानीं वदतु सः किं नाम भवतः राजा सः आजादः आजादः कः भवतः नाम योगेशः सः योगेशः यः एव पाठितं मया मूर्धन्य उच्चारणम् अस्ति गृहम् आम्रम् एतत् आम्रफलम् तत् आम्रफलम् उपनेत्रम् एतत् उपनेत्रम् प्रश्नं न कृतवान् एतत् किम् एतत् किम् विमानम् एतत् विमानम् एतत् किम् कर्णकुण्डलम् कर्णकुण्डलम् एतत् कर्णकुण्डलम् एतत् किम् न इदानीं एकः तु सहायकः सर्वदा आवश्यकः भविष्यति एतदपि चालनीयमस्ति अहं भवती भवती आकांक्षा भवतः नाम किम् मम नाम संदीप संदीप। मम नाम संदीप संदीप भवती भवान् कः भवान् संदीपः भवती का आकांक्षा भवती आकांक्षा भवान् कः भवान् संदीपः अहं श्रीशः अतः भवान् कः हाँ द्वितीय पंक्तौ भवान् कः भवान् कः भवान् कः अहं योगेशः भवती पृच्छतु
भवती का अहं नम्रता हाँ भवती पृच्छतु अहं भवती का अहं विनति हाँ पृच्छतु अहं पूजा पृच्छतु उच्चैः पार्श्वे अस्ति हाँ भवान् पृच्छतु पार्श्वे तत्तु अत्र आसीत् भारतवर्षस्य मध्यभागः मध्यप्रदेशः हाँ उत्तमम् बिहार प्रदेशस्य राजधानी पाटलिपुत्र वृक्ष भारतवर्षस्य सांस्कृतिक राजधानी वाराणसी वृक्षस्य शाखा पुष्पस्य सुगन्धः अतः तादृशानि भिन्नानि भिन्नानि वाक्यानि रचनीयानि रामस्य भ्राता लक्ष्मणः हाँ तु एतानि वाक्यानि तु इदानीम् आगतानि नूतनं वाक्यं रचनीयम् वाराणस्याः द्वारपालः भैरवः अस्ति नारदस्य वीणा महती नारदस्य वीणा महती वर्षा ऋतुः वर्षायाः ऋतुः सरस्वत्याः वीणाः हाँ सरस्वत्याः वीणा पर्याप्तं सरस्वत्याः वीणा कच्छपि अग्रे मास्तु सरस्वत्याः वीणा शिक्षकस्य ज्ञानं ज्ञानं शिक्षकस्य ज्ञानं पुनः ज्ञानं हाँ अयोध्यायाः दीपोत्सवः भारतस्य प्रदेशः बिहार दीर्घं दीर्घं वाक्यं न केवलं सम्बन्धः दर्शनीयः अतः स्त्रीलिङ्गे वा पुल्लिङ्गे वा नपुंसकलिङ्गे वा वेदव्यास महाकाव्यं वेदव्यासस्य महाकाव्यम् इति पर्याप्तम् शिवस्य त्रिशूलः शिवस्य आयुधम् हाँ उपमा कालिदास किन्तु हरि ओम सर्वे शृण्वन्तु हाँ एतावत् दीर्घं न उक्तवान् वाटिका महामना इति पुल्लिङ्गे अस्ति अतः महामनायाः इति न भवति गणेशस्य वाहनं महोदयस्य उपनेत्रम् हाँ व्यासस्य पुराणं कस्य व्यासस्य पुराणं महाभारतस्य लेखकः वेदव्यासः हाँ महाभारतस्य लेखकः इति पर्याप्तम् रामस्य हाँ हाँ कपाटिकायाः वर्णः शुभ्रः व्याकरणस्य सूत्रं हाँ व्याकरणस्य सूत्रम् अर्जुनस्य गाण्डीवः हाँ अर्जुनस्य गाण्डीवः संस्कृतस्य पाठशाला संस्कृतस्य पाठशाला इदानीम् अग्रे एषः चषकः अस्ति
एषः चषकः अस्ति जलं नास्ति चषकः अस्ति जलं नास्ति इदानीं शब्दद्वयस्य प्रयोगः करणीयः बुभुक्षा अस्ति भोजनं नास्ति बुभुक्षा अस्ति भोजनं नास्ति उत्तम क्रीडा में अस्ति दर्शक नास्ति क्रीडा में अस्ति दर्शक नास्ति लेखनी अस्ति पत्रता नास्ति लेखनी अस्ति पत्रता नास्ति कर्गदः नास्ति लेखनी अस्ति कर्गदः नास्ति अध्यापकः अस्ति अध्यापिका नास्ति अध्यापकः अस्ति छात्रः नास्ति आचार्य अस्ति छात्रः नास्ति व्यजनमस्ति विद्युत् नास्ति विद्युत् नास्ति यस्य विभक्ति प्रत्ययः ज्ञातः तस्य उच्चारणं करणीयम् एक निमिषं हाँ वदतु चलचित्रम् अस्ति दर्शकः नास्ति नहीं शनै शनै वदतु प्रतिमा अस्ति मानवीय मौल्य नास्ति हाँ तस्यैव प्रतिमा भोजनं कुतः कुत्र अस्ति स्थालिका नास्ति चेत् व्यजनं विद्युत् प्रेम पत्रिका नास्ति प्रेमिका नास्ति पत्रिका पत्रम् व्यजनमस्ति वायुः नास्ति वायुः नास्ति व्यजनं कथमस्ति केवलं तिष्ठति न भ्रमति हाँ उत्तमं लेखनी अस्ति अस्तु द्रोणी अस्ति जलं नास्ति अस्तु अस्तु कक्षा चलति कक्षा चलति कक्षा चलति किम् कक्षा चलति आम्रफलं नास्ति आम्रफलं वायुः नास्ति न वायुः अस्ति अतः आम न इति योजयित्वा वाक्यं रचनीयम् भवान् अस्ति किम् अस्मि श्वः संस्कृतसम्भाषणकक्षा चलिष्यति वा आं चलिष्यति एतावत् दीर्घं न पृष्ठभागे उपविष्टाः ते वदेयुः तेषां सहभागः नास्ति उत्थाय वदन्तु एकमेकं वाक्यम् आम न इति शब्दद्वयस्य प्रयोगः अथवा एकस्य शब्दस्य प्रयोगः वृष्टिः अस्ति किम् न वृष्टिः नास्ति न वृष्टिः नास्ति आरक्षकः गृह्णाति किम् न
आरक्षकः गृह्णाति किं न आरक्षकः नास्ति भवन्तः वदन्तु मया वक्तव्यम् इति नास्ति गोलदीपः नास्ति दण्डदीपः नास्ति वा भोजनं नास्ति आम न इति प्रयोगः करणीयः अस्ति इदानीं पर्यायः यदि पर्यायः अस्ति तर्हि किं कथं पृष्टव्यं भोजनम् अस्ति वा नास्ति अत्र पर्यायद्वयम् अतः वा इति प्रष्टुं शक्यते भोजनम् अस्ति वा अस्ति नास्ति द्वयमपि शक्यते ज्ञानम् अस्ति वा ज्ञानं नास्ति बुद्धिः अस्ति वा सुगन्धः अस्ति वा चषकः अस्ति वा किमपि तु अस्ति छात्राः कक्षा अस्ति वा कक्षा अस्ति तो वा आम न आम कक्षा अस्ति न नास्ति वा इति यदि पर्यायद्वयमस्ति चेत् वा इति पृच्छा भवति एतद्वा तद्वा महोदयः तत्र अस्ति महोदयः कुत्र अस्ति महोदयः फलकः अत्र अस्ति फलकः महोदयः तत्र फलकः महोदयः तत्र अस्ति अतः अत्र किं तत्र किं वक्तव्यम् एकमेकं वाक्यं भवान् उपविष्टः अस्ति आसन्दः अस्ति अत्र तत्र प्रयोगः करणीयः अत्र टिप्पणी पुस्तिका तत्र अत्र बालिका तत्र बालकः अत्र रामः तत्र सीता अत्र लेखनी तत्र जलकूपी अत्र छात्र तत्र शिक्षक अत्र कर्गजः तत्र लेखनी अत्र आसन्दः तत्र उत्पीठिका ते पृष्ठभागे उपविष्टाः ते वदेयुः ते किमपि न वदन्ति इदानीम् अहं प्रश्नं करोमि कुत्र कुत्र जलं कुत्र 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 इति प्रश्नः भवति चेत् कुत्र इति वक्तव्यम् अनन्तरं सर्वत्र वायुः कुत्र अस्ति वायुः ईश्वरः कुत्र अस्ति ईश्वरः सर्वत्र अस्ति इदानीं किं किं सर्वत्र अस्ति इति वदन्तु
यस्य प्रकाशः सर्वत्र ईश्वर सर्वत्र अस्ति। हाँ आकाशः सर्वत्र हाँ एकेन उत्थाय वाक्यं वक्तव्यम् आकाशः सर्वत्र अस्ति। हाँ चंद्रमा सर्वत्र अस्ति। हाँ पृथ्वी सर्वत्र अस्ति। किम पृथ्वी जलम सर्वत्र अस्ति। जलम सर्वत्र अस्ति। हाँ चंद्रमा सर्वत्र अस्ति। कारयानम् अन्यत्र अस्ति। कारयानम् अत्र नास्ति, कारयानम् अन्यत्र अस्ति। देवालयः अन्यत्र अस्ति। मार्गः हाँ पुस्तकालयः अन्यत्र अस्ति। किं किम् अन्यत्र वदन्तु कृपया उत्थाय एकः उत्थाय वदेत्। कारणम् उपविश्य वदन्ति चेत् सर्वे समानसमये वदन्ति। पिता अन्यत्र अस्ति। अन्यत्र ग्रामः अन्यत्र अस्ति। पर्वत क्षेत्र अन्यत्र अस्ति। पर्वतः अन्यत्र अस्ति। हाँ नदी अन्यत्र अस्ति। मधुबनम् अन्यत्र अस्ति। राजा अन्यत्र अस्ति। राता अन्यत्र अस्ति। द्विचक्रिका अन्यत्र अस्ति। द्विचक्रिका अन्यत्र अस्ति। रेलयानम् अन्यत्र अस्ति। रेलयानम् अन्यत्र अस्ति। हाँ एकत्र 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 अस्ति। एकत्र अस्ति। समूहः एकत्र अस्ति। हाँ एकत्र। अनन्तरम् इदानीम् अहम् अभिनयं करोमि, तस्य अनुवर्तनं करणीयम्। अत्र तत्र अन्यत्र सर्वत्र एकत्र कुत्र कुत्र मम नासिका। हाँ भवान् आगच्छतु अग्रे। भवान् आगच्छतु। तिष्ठतु तत्र मुखं करोतु। हाँ भवतः ललाटः कुत्र? भवान् वदतु। मम ललाटः अत्र। अनन्तरं भवतः ओष्ठः कुत्र? ओष्ठः। भवतः नयनं कुत्र? भवतः मुखेन वदतु। मम कर्णः अत्र। बुद्धिः अन्यत्र इति। तो इदानीं
भवान् उत्तिष्ठतु पृच्छतु भवतः हस्तः प्रश्नं करोतु भवतः हस्तः कुत्र भवतः पादः कुत्र भवान् उत्तरं वदतु मम पादः मम पादः भवान् प्रश्नं करोतु एषा उत्तरं वदेत् भवतः जिह्वाकः नहीं जिह्वा कुत्र भवतः जिह्वा कुत्र मम जिह्वा भवान् उत्तरं तथा उत्तरं वदति मम जिह्वा अस्ति जिह्वा अत्र अस्ति भवतः ध्यानं कुत्र अंगानां विषये भवान् अन्यः उत्थाय पृच्छतु भवतः नाभिः नाभिः कुत्र कुत्र इति हरि ओम् पूर्ण भवतः नाभिः कुत्र इदानीम् अस्ति अपि पाठितम् अतः भवतः नाभिः कुत्र अस्ति भवतः नाभिः कुत्र अस्ति मम नाभिः अत्र अस्ति भवतः प्रेमिका कुत्र अस्ति भवतः प्रेमिका कुत्र अस्ति अंगानां नाम गच्छतु एका आगच्छतु अग्रे एका आगच्छतु एका कापि आगच्छतु भवत्याः कुण्डलं कुत्र मम कुण्डलम् अत्र अस्ति हाँ भवत्याः उपनेत्रं कुत्र मम उपनेत्रम् अत्र अस्ति अत्र अस्ति अत्र अस्ति भवत्याः नेत्रं भवतः भवत्याः भवतः भवत्याः कुत्र अत्र अस्ति कर्णः अनन्तरं हस्तः हस्तः पादः भवतः हस्तघटी कुत्र पश्यतु घटी अत्र अस्ति अत्र महोदय भवत्याः केशः कुत्र घटी अस्ति मम केशः अत्र अस्ति भवत्याः चरणपादुका कुत्र इतोपि एकं पत्रकं सर्वेषां हस्ते स्यात् संख्यापत्रकं न दत्तं सर्वे मम पृष्ठतः वदन्ति एकं द्वे त्रीणि चत्वारि पंच षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पंचदश षोडश सप्तदश अष्टादश नवदश विंशतिः त्रिंशत् चत्वारिंशत् पंचाशत् षष्ठिः सप्ततिः अशीतिः नवतिः शतं पुनः एकं द्वे त्रीणि चत्वारि पंच षट् सप्त अष्ट नव दश एकादश
चतुर्दश पंचदश षोडश सप्तदश अष्टादश नवदश विंशतिः त्रिंशत् चत्वारिंशत् पंचाशत् षष्ठिः सप्ततिः अशीतिः नवतिः शतम् इदानीं गत्या वक्तव्यम् एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः तावदति दशपर्यन्तं तावदति एकः उत्थाय वदेत् अन्ये पृष्ठभागे सन्ति ते वदतु एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः उत्तमम् एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश एकोनविंशतिः नवदश नवदश अत्र अस्मिन् भागे पृष्ठभागे वदतु शीघ्रं शृण्वन्तु सर्वे सप्त अष्ट नव दश एकादश द्वादश त्रयोदश पञ्चदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश एषा बालिका वदतु अत्र आगत्य वदतु उच्चैः वदतु अग्रे भवतु एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः श्वः शतं पर्यन्तं वक्तव्यम् इदानीं समयः दशवादनम् अस्ति किन्तु 12वादनं लिखितमस्ति दशवादनम् एकवादनं द्विवादनं त्रिवादनं चतुर्वादनं पंचवादनं द्वादश सेकंड अस्ति वा तत्र केवलं सूचिद्वयमेव दृश्यते
षड्वादनम सप्तवादनम अष्टवादनम नववादनम दशवादनम एकादशवादनम वदति चेत् सर्वे शुश्रूषन् माता सार्धपञ्चवादने कन्यावन्दनं करोति न उत्तिष्ठति सार्धत्रिवादने जागरणम् अत्र नास्ति क्रियापदम् अत्रत्य क्रियापदं प्रयुक्तम् सपादद्वादशवादने वस्त्रं प्रक्षालयत् वस्त्रम् प्रक्षालयत् द्वादशवादने भ्रमति अभिषेकः दशवादने चलचित्रं पश्यति तत् चलचित्रं पश्यति प्रायः सार्धचतुर्वादने शिबिरे गच्छति तत् शिबिरं त्यजति प्रायः अस्तु पर्याप्तं अस्माभिः एका कथा श्रोतव्या कथा बहु सरला प्राथमिकी कक्षायां पाठयन्ति एकः काकः अस्ति काकः पिपासितः अस्ति काकः जलम् इच्छति सः अत्र पश्यति तत्र पश्यति सर्वत्र पश्यति जलम् कुंभः अस्ति घटः अस्ति घटे जलम् अस्ति किंतु अधः अस्ति अल्पं जलम् अस्ति अतः काकः एकं पाषाणखण्डं आनयति जले क्षिपति द्वितीयम् आनयति पुनः जले क्षिपति वारं वारं करोति तेन जलम् उपरि आगच्छति काकः जलं पिबति काकस्य क्षुधा शांता भवति क्षुधा पिपासा पिपासा शांता भवति काकः स्वनीडं गच्छति सरला कथा सर्वैः आशयः ज्ञातः तो शनैः शनैः अस्माभिः प्रतिदिनम् एकम् एकं वाक्यं वर्धनीयमस्ति अद्य अस्माभिः एकं वाक्यम् उक्तं श्वः अस्माभिः वाक्यद्वयं वक्तव्यं पाठनानन्तरम् अस्माभिः वाक्यद्वयं वक्तव्यम् अत्र अद्य यत् पाठितं तस्य आधारेण एकं वाक्यं सर्वे वक्तुं शक्नुवन्ति किं वाक्यम् अहं न सः भवान् भवती एषः सः अत्र तत्र समयः हरि ओं सर्वे उपविशन्तु किमर्थम् उत्थाय गच्छन्नस्ति इदानीं कल्याणमन्त्रं वदामि
मम अनन्तरं सर्वे पंक्तिशः वदन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। पुनर्मिलामः श्वः। धन्यवादः। अद्य केचन विलम्बेन आगताः, कृपया सर्वे समये प्राप्नुवन्तु।